Добро пожаловать в пространство изменений, где ваши желания и мечты находят поддержку и силу для воплощения. Не забудьте подписаться и нажать колокольчик, чтобы видеть новости канала. श्रीं क्लीं महालक्ष्म्यै नमः। मम जीवनस्य सर्वे क्लेशा शक्तिरूपे परिवर्तन्ताम्। तनाः अस्ति धनप्रवाह भवतु, यत् अशान्तिः अस्ति सा अशान्तिः अस्ति, सा सृजशक्ति भवतु। यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु, यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु। अहं स्वशक्तिं स्वीत्य समृद्धिम् आकर्षयामि। अहं कष्टान् सुवर्णरूपे परिवर्तयामि। अहं प्रत्येकं भावं लाभरूपे परिवर्तयामि। मम मनः स्थिरं, मम हृदयम् उद्घाटितं, मम ऊर्जा मुक्तप्रवाहेन धनम् आकर्षयति। ॐ श्रीं धनस्य बीजम्, ॐ ह्रीं परिवर्णस्य शक्ति, ॐ क्लीं आकर्णस्य चुम्बकत्वम्। अहं सम्पन्ना अस्मि। अहं धनप्रवाहस्य केन्द्रम् अस्मि। अहं सृजामि, आकर्षयामि, धारयामि। समृद्धिः मम स्वभावः, धनं मम अधिकारः, प्रवाहः मम सत्यम्। ॐ श्रीं क्लीं नमः। श्रीं क्लीं महालक्ष्म्यै नमः। मम जीवनस्य सर्वे क्लेशा शक्तिरूपे परिवर्तन्ताम्। तनाः अस्ति धनप्रवाह भवतु, यत् अशान्तिः अस्ति सा अशान्तिः अस्ति, सा सृजशक्ति भवतु। यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु, यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु। अहं स्वशक्तिं स्वीत्य समृद्धिम् आकर्षयामि।
अहं कष्टान् सुवर्णरूपे परिवर्तयामि अहं प्रत्येकं भावं लाभरूपे परिवर्तयामि मम मनः स्थिरं मम हृदयम् उद्घाटितं मम ऊर्जा मुक्तप्रवाहेन धनम् आकर्षयति ॐ श्रीं धनस्य बीजम् ॐ ह्रीं परिवर्णस्य शक्ति ॐ क्लीं आकर्णस्य चुम्बकत्वम् अहं सम्पन्ना अस्मि अहं धनप्रवाहस्य केन्द्रम् अस्मि अहं सृजामि आकर्षयामि धारयामि समृद्धिः मम स्वभावः धनं मम अधिकारः प्रवाहः मम सत्यम् ॐ श्रीं क्लीं नमः ॐ श्रीं क्लीं महालक्ष्म्यै नमः मम जीवनस्य सर्वे क्लेशाः शक्तिरूपे परिवर्तन्ताम् यत् तनाः अस्ति धनप्रवाहः भवतु यत् अशान्तिः अस्ति सा अशान्तिः अस्ति सा सृजशक्ति भवतु यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु अहं स्वशक्तिं स्वीत्य समृद्धिम् आकर्षयामि अहं कष्टान् सुवर्णरूपे परिवर्तयामि अहं प्रत्येकं भावं लाभरूपे परिवर्तयामि मम मनः स्थिरं मम हृदयम् उद्घाटितं मम ऊर्जा मुक्तप्रवाहेन धनम् आकर्षयति ॐ श्रीं धनस्य बीजम् ॐ ह्रीं परिवर्णस्य शक्ति ॐ क्लीं आकर्णस्य चुम्बकत्वम् अहं सम्पन्ना अस्मि अहं धनप्रवाहस्य केन्द्रम् अस्मि अहं सृजामि आकर्षयामि धारयामि समृद्धिः मम स्वभावः धनं मम अधिकारः प्रवाहः मम सत्यम् ॐ श्रीं क्लीं नमः महालक्ष्म्यै नमः।
मम जीवनस्य सर्वे क्लेशा शक्तिरूपे परिवर्तन्ताम् यत्तनाः अस्ति धनप्रवाह भवतु, यत् अशान्तिः अस्ति सा अशान्तिः अस्ति, सा सृजशक्ति भवतु। यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु, यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु। अहं स्वशक्तिं स्वीत्य समृद्धिम् आकर्षयामि, अहं कष्टान् सुवर्णरूपे परिवर्तयामि। अहं प्रत्येकं भावं लाभरूपे परिवर्तयामि। मम मनः स्थिरं, मम हृदयम् उद्घाटितं, मम ऊर्जा मुक्तप्रवाहेन धनम् आकर्षयति। ॐ श्रीं धनस्य बीजम्, ॐ ह्रीं परिवर्णस्य शक्ति, ॐ क्लीं आकर्णस्य चुम्बकत्वम्। अहं सम्पन्ना अस्मि, अहं धनप्रवाहस्य केन्द्रम् अस्मि, अहं सृजामि आकर्षयामि धारयामि। समृद्धिः मम स्वभावः, धनं मम अधिकारः, प्रवाहः मम सत्यम्। ॐ श्रीं क्लीं नमः। श्रीं क्लीं महालक्ष्म्यै नमः। मम जीवनस्य सर्वे क्लेशा शक्तिरूपे परिवर्तन्ताम्। यत्तनाः अस्ति धनप्रवाह भवतु, यत् अशान्तिः अस्ति सा अशान्तिः अस्ति, सा सृजशक्ति भवतु। यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु, यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु। अहं स्वशक्तिं स्वीत्य समृद्धिम् आकर्षयामि, अहं कष्टान् सुवर्णरूपे परिवर्तयामि। अहं प्रत्येकं भावं लाभरूपे परिवर्तयामि। मम मनः स्थिरं, मम हृदयम् उद्घाटितं, मम ऊर्जा मुक्तप्रवाहेन धनम् आकर्षयति। ॐ श्रीं धनस्य बीजम्, ॐ ह्रीं परिवर्णस्य शक्ति, ॐ क्लीं आकर्णस्य चुम्बकत्वम्। अहं सम्पन्ना अस्मि, अहं धनप्रवाहस्य केन्द्रम् अस्मि, अहं सृजामि आकर्षयामि धारयामि। समृद्धिः मम स्वभावः, धनं मम अधिकारः, प्रवाहः मम सत्यम्। ॐ श्रीं क्लीं
श्रीं क्लीं महालक्ष्म्यै नमः। मम जीवनस्य सर्वे क्लेशा शक्तिरूपे परिवर्तन्ताम्। यत् तनाः अस्ति धनप्रवाह भवतु, यत् अशान्तिः अस्ति सा अशान्तिः अस्ति, सा सृजशक्ति भवतु। यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु। यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु। अहं स्वशक्तिं स्वीत्य समृद्धिम् आकर्षयामि। अहं कष्टान् सुवर्णरूपे परिवर्तयामि। अहं प्रत्येकं भावं लाभरूपे परिवर्तयामि। मम मनः स्थिरं, मम हृदयम् उद्घाटितं, मम ऊर्जा मुक्तप्रवाहेन धनम् आकर्षयति। ॐ श्रीं धनस्य बीजम्, ॐ ह्रीं परिवर्णस्य शक्ति, ॐ क्लीं आकर्णस्य चुम्बकत्वम्। अहं सम्पन्ना अस्मि। अहं धनप्रवाहस्य केन्द्रम् अस्मि। अहं सृजामि, आकर्षयामि, धारयामि। समृद्धिः मम स्वभावः, धनं मम अधिकारः, प्रवाहः मम सत्यम्। ॐ श्रीं क्लीं नमः। ॐ श्रीं क्लीं महालक्ष्म्यै नमः। मम जीवनस्य सर्वे क्लेशा शक्तिरूपे परिवर्तन्ताम्। यत् तनाः अस्ति धनप्रवाह भवतु, यत् अशान्तिः अस्ति सा अशान्तिः अस्ति, सा सृजशक्ति भवतु। यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु। यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु। अहं स्वशक्तिं स्वीत्य समृद्धिम् आकर्षयामि। अहं कष्टान् सुवर्णरूपे परिवर्तयामि। अहं प्रत्येकं भावं लाभरूपे परिवर्तयामि। मम मनः स्थिरं, मम हृदयम् उद्घाटितं, मम ऊर्जा मुक्तप्रवाहेन धनम् आकर्षयति। ॐ श्रीं धनस्य बीजम्, ॐ ह्रीं परिवर्णस्य शक्ति, ॐ क्लीं आकर्णस्य चुम्बकत्वम्। अहं सम्पन्ना अस्मि। अहं धनप्रवाहस्य केन्द्रम् अस्मि। अहं सृजामि, आकर्षयामि, धारयामि। समृद्धिः मम स्वभावः, धनं मम
अधिकारः प्रवाह मम सत्यम् ॐ श्रीं क्लीं नमः। ॐ श्रीं क्लीं महालक्ष्म्यै नमः। मम जीवनस्य सर्वे क्लेशा शक्तिरूपे परिवर्तन्ताम्। यत्तनाः अस्ति धनप्रवाह भवतु, यत् अशान्तिः अस्ति सा अशान्तिः अस्ति, सा सृजशक्ति भवतु। यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु। यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु। अहं स्वशक्तिं स्वीत्य समृद्धिम् आकर्षयामि। अहं कष्टान् सुवर्णरूपे परिवर्तयामि। अहं प्रत्येकं भावं लाभरूपे परिवर्तयामि। मम मनः स्थिरं, मम हृदयम् उद्घाटितं, मम ऊर्जा मुक्तप्रवाहेन धनम् आकर्षयति। ॐ श्रीं धनस्य बीजम्, ॐ ह्रीं परिवर्तनस्य शक्ति, ॐ क्लीं आकर्षणस्य चुम्बकत्वम्। अहं सम्पन्ना अस्मि। अहं धन प्रवास्य केन्द्रम् अस्मि। अहं सृजामि, आकर्षयामि, धारयामि। समृद्धिः मम स्वभावः, धनं मम अधिकारः, प्रवाह मम सत्यम् ॐ श्रीं क्लीं नमः। ॐ श्रीं क्लीं महालक्ष्म्यै नमः। मम जीवनस्य सर्वे क्लेशा शक्तिरूपे परिवर्तन्ताम्। यत्तनाः अस्ति धनप्रवाह भवतु, यत् अशान्तिः अस्ति सा अशान्तिः अस्ति, सा सृजशक्ति भवतु। यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु। यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु। अहं स्वशक्तिं स्वीत्य समृद्धिम् आकर्षयामि। अहं कष्टान् सुवर्णरूपे परिवर्तयामि। अहं प्रत्येकं भावं लाभरूपे परिवर्तयामि।
स्थिरं मम हृदयम् उद्घाटितं मम ऊर्जा मुक्तप्रवाहेन धनम् आकर्षयति ॐ श्रीं धनस्य बीजम् ॐ ह्रीं परिवर्णस्य शक्ति ॐ क्लीं आकर्णस्य चुम्बकत्वम् अहं सम्पन्ना अस्मि अहं धन प्रवास्य केन्द्रम् अस्मि अहं सृजामि आकर्षयामि धारयामि समृद्धिः मम स्वभावः धनं मम अधिकारः प्रवाहः मम सत्यम् ॐ श्रीं क्लीं नमः ॐ श्रीं क्लीं महालक्ष्म्यै नमः मम जीवनस्य सर्वे क्लेशा शक्तिरूपे परिवर्तन्ताम् यत्तनाः अस्ति धनप्रवाहः भवतु यत् अशान्तिः अस्ति सा अशान्तिः अस्ति सा सृजशक्ति भवतु यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु अहं स्वशक्तिं स्वीत्य समृद्धिम् आकर्षयामि अहं कष्टान् सुवर्णरूपे परिवर्तयामि अहं प्रत्येकं भावं लाभरूपे परिवर्तयामि मम मनः स्थिरं मम हृदयम् उद्घाटितं मम ऊर्जा मुक्तप्रवाहेन धनम् आकर्षयति ॐ श्रीं धनस्य बीजम् ॐ ह्रीं परिवर्णस्य शक्ति ॐ क्लीं आकर्णस्य चुम्बकत्वम् अहं सम्पन्ना अस्मि अहं धन प्रवास्य केन्द्रम् अस्मि अहं सृजामि आकर्षयामि धारयामि समृद्धिः मम स्वभावः धनं मम अधिकारः प्रवाहः मम सत्यम् ॐ श्रीं क्लीं नमः श्रीं क्लीं महालक्ष्म्यै नमः मम जीवनस्य सर्वे क्लेशा शक्तिरूपे परिवर्तन्ताम्
तनाः अस्ति धनप्रवाह भवतु यत् अशान्तिः अस्ति सा अशान्तिः अस्ति सा सृजशक्ति भवतु यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु अहं स्वशक्तिं स्वीत्य समृद्धिम् आकर्षयामि अहं कष्टान् सुवर्णरूपे परिवर्तयामि अहं प्रत्येकं भावं लाभरूपे परिवर्तयामि मम मनः स्थिरं मम हृदयम् उद्घाटितं मम ऊर्जा मुक्तप्रवाहेन धनम् आकर्षयति ॐ श्रीं धनस्य बीजम् ॐ ह्रीं परिवर्णस्य शक्ति ॐ क्लीं आकर्णस्य चुम्बकत्वम् अहं सम्पन्ना अस्मि अहं धनप्रवाहस्य केन्द्रम् अस्मि अहं सृजामि आकर्षयामि धारयामि समृद्धिः मम स्वभावः धनं मम अधिकारः प्रवाहः मम सत्यम् ॐ श्रीं क्लीं नमः ॐ श्रीं क्लीं महालक्ष्म्यै नमः मम जीवनस्य सर्वे क्लेशा शक्तिरूपे परिवर्तन्ताम् यत् तनाः अस्ति धनप्रवाह भवतु यत् अशान्तिः अस्ति सा अशान्तिः अस्ति सा सृजशक्ति भवतु यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु अहं स्वशक्तिं स्वीत्य समृद्धिम् आकर्षयामि अहं कष्टान् सुवर्णरूपे परिवर्तयामि अहं प्रत्येकं भावं लाभरूपे परिवर्तयामि मम मनः स्थिरं मम हृदयम् उद्घाटितं मम ऊर्जा मुक्तप्रवाहेन धनम् आकर्षयति ॐ श्रीं धनस्य बीजम् ॐ ह्रीं परिवर्णस्य शक्ति ॐ क्लीं आकर्णस्य चुम्बकत्वम् अहं सम्पन्ना अस्मि अहं धनप्रवाहस्य केन्द्रम् अस्मि अहं सृजामि आकर्षयामि धारयामि समृद्धिः मम स्वभावः धनं मम अधिकारः प्रवाहः मम सत्यम् ॐ श्रीं क्लीं नमः
महालक्ष्म्यै नमः। मम जीवनस्य सर्वे क्लेशा शक्तिरूपे परिवर्तन्ताम्। यत् तनाः अस्ति धनप्रवाह भवतु, यत् अशान्तिः अस्ति सा अशान्तिः अस्ति, सा सृजशक्ति भवतु। यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु। यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु। अहं स्वशक्तिं स्वीत्य समृद्धिम् आकर्षयामि। अहं कष्टान् सुवर्णरूपे परिवर्तयामि। अहं प्रत्येकं भावं लाभरूपे परिवर्तयामि। मम मनः स्थिरं, मम हृदयम् उद्घाटितं, मम ऊर्जा मुक्तप्रवाहेन धनम् आकर्षयति। ॐ श्रीं धनस्य बीजम्, ॐ ह्रीं परिवर्णस्य शक्ति, ॐ क्लीं आकर्णस्य चुम्बकत्वम्। अहं सम्पन्ना अस्मि। अहं धनप्रवाहस्य केन्द्रम् अस्मि। अहं सृजामि, आकर्षयामि, धारयामि। समृद्धिः मम स्वभावः, धनं मम अधिकारः, प्रवाहः मम सत्यम्। ॐ श्रीं क्लीं नमः। ॐ श्रीं क्लीं महालक्ष्म्यै नमः। मम जीवनस्य सर्वे क्लेशा शक्तिरूपे परिवर्तन्ताम्। यत् तनाः अस्ति धनप्रवाह भवतु, यत् अशान्तिः अस्ति सा अशान्तिः अस्ति, सा सृजशक्ति भवतु। यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु। यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु। अहं स्वशक्तिं स्वीत्य समृद्धिम् आकर्षयामि। अहं कष्टान् सुवर्णरूपे परिवर्तयामि। अहं प्रत्येकं भावं लाभरूपे परिवर्तयामि। मम मनः स्थिरं, मम हृदयम् उद्घाटितं, मम ऊर्जा मुक्तप्रवाहेन धनम् आकर्षयति। ॐ श्रीं धनस्य बीजम्, ॐ ह्रीं परिवर्णस्य शक्ति, ॐ क्लीं आकर्णस्य चुम्बकत्वम्। अहं सम्पन्ना अस्मि। अहं धनप्रवाहस्य केन्द्रम् अस्मि। अहं सृजामि, आकर्षयामि, धारयामि। समृद्धिः मम स्वभावः, धनं मम अधिकारः,
श्रीं क्लीं महालक्ष्म्यै नमः। मम जीवनस्य सर्वे क्लेशा शक्तिरूपे परिवर्तन्ताम्। यत् तनाः अस्ति धनप्रवाह भवतु, यत् अशान्तिः अस्ति सा अशान्तिः अस्ति, सा सृजशक्ति भवतु। यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु। यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु। अहं स्वशक्तिं स्वीत्य समृद्धिम् आकर्षयामि। अहं कष्टान् सुवर्णरूपे परिवर्तयामि। अहं प्रत्येकं भावं लाभरूपे परिवर्तयामि। मम मनः स्थिरं, मम हृदयम् उद्घाटितं, मम ऊर्जा मुक्तप्रवाहेन धनम् आकर्षयति। ॐ श्रीं धनस्य बीजम्, ॐ ह्रीं परिवर्तनस्य शक्ति, ॐ क्लीं आकर्षणस्य चुम्बकत्वम्। अहं सम्पन्ना अस्मि। अहं धनप्रवाहस्य केन्द्रम् अस्मि। अहं सृजामि, आकर्षयामि, धारयामि। समृद्धिः मम स्वभावः, धनं मम अधिकारः, प्रवाहः मम सत्यम्। ॐ श्रीं क्लीं नमः। श्रीं क्लीं महालक्ष्म्यै नमः। मम जीवनस्य सर्वे क्लेशा शक्तिरूपे परिवर्तन्ताम्। तनाः अस्ति धनप्रवाह भवतु, यत् अशान्तिः अस्ति सा अशान्तिः अस्ति, सा सृजशक्ति भवतु। यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु। यत् भ्रमा अस्ति सः स्पष्टदृष्टि भवतु। अहं स्वशक्तिं स्वीत्य समृद्धिम् आकर्षयामि। अहं कष्टान् सुवर्णरूपे परिवर्तयामि। अहं प्रत्येकं भावं लाभरूपे परिवर्तयामि। मम मनः स्थिरं, मम हृदयम् उद्घाटितं, मम ऊर्जा मुक्तप्रवाहेन धनम् आकर्षयति। ॐ श्रीं धनस्य बीजम्, ॐ ह्रीं परिवर्तनस्य शक्ति, ॐ क्लीं आकर्षणस्य चुम्बकत्वम्। अहं सम्पन्ना अस्मि। अहं धनप्रवाहस्य केन्द्रम् अस्मि। अहं सृजामि, आकर्षयामि, धारयामि। समृद्धिः मम स्वभावः, धनं मम
राधिका